ॐ श्रीमात्रे नमः। श्रीवाराही देवी स्तुतिः। ध्यानम्। कृष्णवर्णां तु वाराही महिषस्तां महोदरीं वरदां दण्डिनीं खड्गं बिभ्रतीं दक्षिणे करे खेटपात्राभयानवामे सूकरास्यां भजाम्यहम्। स्तुतिः। नमोऽस्तु देवि वाराही जयैकारस्वरूपिणी जपित्वा भूमिरूपेण नमो भगवतः प्रिये। जयक्रोडास्तु वाराही देवि त्वां च नामाम्यहं जयवाराहि विश्वेशी मुख्यवाराहि ते नमः। मुख्यवाराहि वन्दे त्वाम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानं वाक्स्तम्भनकरी नमः। नमस्तम्भिनी स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः। रन्धे रन्धिनि वन्दे त्वां नमो देवी तु मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाह्वास्तम्भकरी वन्दे चित्तस्तम्भिनि ते नमः। चक्षुस्तम्भिनि त्वां मुख्यस्तम्भिनी ते नमो नमः। जगत्स्तम्भिनि वन्दे त्वं जिह्वावस्तम्भनकारिणी। स्तम्भनं कुरु शत्रूणां कुर मे शत्रुनाशनं शीघ्रं वश्यं च कुरते योग्नि वाचात्मके नमः। चतुष्टयरूपे त्वां शरणं सर्वदा भजे। होमात्मके फट् रूपेण जयाध्यानके शिवे। देहि मे सकलान् कामान् वाराहि जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। अनुग्रहस्तुति। किं दुष्करं त्वयि मनोविश्यं गतायां किं दुर्लभं त्वयि विधानवदार्चितायां किं दुष्करं त्वयि प्रकृतश्रुतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसाम्। इति श्रीवाराही देवी स्तुतिः। ॐ श्रीमात्रे नमः।